श्रेयति राजाय विवेकानंद सूरये सच्चित् सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे अंधर्वाच्या विद्या द्वितीय सचिव से प्रभवतो विवर्ता यस्यैते वियदनिलतेजो भवनजः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतं श्रीगुरुभ्यो नमः। भामती ग्रंथस्य पाठः आरब्धः अस्ति। गतदिने अस्माभिः मंगलश्लोकानां अर्थः दृष्टः। योऽयं मंगलश्लोकः मया इदानीम् उच्चारितः, अयमेकः मुख्यः श्लोकः, अन्ये च श्लोकाः सूत्रकारभाष्यकारप्रभृतीनां नमस्काररूपाः ते श्लोकाः, तेषाम् अर्थः उक्त एव अस्ति। इदानीं विषयं प्रारभामहे। अथातो ब्रह्मजिज्ञासा इति इदं शारीरकमीमांसाशास्त्रस्य आद्यं सूत्रम्। शारीरकमीमांसाशास्त्रं, ब्रह्ममीमांसाशास्त्रं, शारीरकमीमांसा, ब्रह्मसूत्रं, वेदान्तदर्शनं इत्येवम् अनेकैः नामभिः इदं शास्त्रं विवक्ष्यते। तत्र प्रथमं सूत्रं अथातो ब्रह्मजिज्ञासा, तस्य सूत्रस्य अर्थः ब्रह्मज्ञानाय वेदान्तविचारः कर्तव्यः इति विवरणरीत्या अर्थः उच्यते। भामतीरीत्या तु सः अर्थः सङ्गच्छते न वा इति अस्माभिः अग्रे द्रष्टव्यमस्ति। एवञ्च ब्रह्मजिज्ञासा प्रतिज्ञाता अनेन सूत्रेण। किन्तु ब्रह्मजिज्ञासा अथवा ब्रह्मविचारः कर्तव्यो न वा इति कश्चन प्रश्नः। कुतोऽयं प्रश्नः? यतः जिज्ञासा क्रियते चेत् कस्मिन् अर्थे जिज्ञासा क्रियते, विचारः क्रियते चेत् कस्मिन् अर्थे विचारः क्रियते? विचार्यस्य यानि लक्षणानि तानि प्रकृते सम्भवन्ति वा? इह शास्त्रे ब्रह्म जिज्ञास्यम्। अतः जिज्ञास्यम् यादृशम् अन्यत् लोके प्रसिद्धम्, एतादृशस्य वस्तुनः जिज्ञासा भवति इति, तादृशं लक्षणं ब्रह्मणः भवितुम् अर्हति वा इति संदेहे सति पूर्वपक्षः आरभ्यते भामत्यां। ब्रह्मणः अथवा आत्मनः जिज्ञास्यत्वमेव भवितुं नार्हति, कुतः इति क्रमेण दर्शयति। आदौ पूर्वपक्षः, ततः परं तस्य समाधानं भाष्यम् आश्रित्य, ततः परं अध्यासभाष्यस्य विवरणं, ततः परं जिज्ञासा सूत्रार्थे प्रवेशः इत्येवं क्रमः। प्रथमतः जिज्ञासा न कर्तव्या इति योऽयं पूर्वपक्षः, सः अस्माभिः ज्ञातव्या। सः पूर्वपक्षः इदानीम् आरभ्यते। एवं भामती पंक्तिः, अथ यदसन्दिग्धमप्रयोजनम् तत्प्रेक्षावत् प्रतिपित्सा गोचरः। यथा
समनस्केन्द्रियसन्निकृष्टः स्फीतालोकमध्यवर्ती घटः करटदन्ता वा तथा चेदं ब्रह्म इति व्यापक विरुद्धोपलब्धिः। कार्थः अथ इति व्याख्यानस्य आरंभ रूपार्थं द्योतयितुं अयं शब्दः प्रयुक्तः। अथ यदसंदिग्धं अप्रयोजनं च पूर्वपक्षी स्वाशयं प्रकटयति ब्रह्म न जिज्ञास्यं कुतः वदति असंदिग्धत्वात् लोके कुत्र जिज्ञासा क्रियते यस्मिन् विषये संदेहः वर्तते तत्र संदेह निवृत्त्यर्थं निर्णयं प्राप्तुं विचारः क्रियते संदिग्धं विचार्यते यद् विचार्यते तत् संदिग्धं भवति अर्थात् तस्मिन् अर्थे संदेहो भवति यत्तु असंदिग्धं इत्युक्तौ यस्मिन् अर्थे संदेह एव नास्ति सः विषयः न विचार्यते यः विचार्यते सः संदिग्धो भवति यस्तु न संदिग्धः यस्मिन् अर्थे संशयो नास्ति सः अर्थः नैव विचार्यते इमं अर्थं प्रकटयति यत् असंदिग्धं तत् प्रेक्षावत् प्रतिपित्सा गोचरो न प्रेक्षा बुद्धि प्रेक्षावान् पुरुषः बुद्धिमान् बुद्धिमतः पुरुषस्य प्रतिपित्सा गोचरः प्रतिपत्तुं ज्ञातुं इच्छा प्रतिपित्सा तद्गोचरः तद्विषयः बुद्धिमन्तो मनुष्याः लोके कं विषयं प्रतिपत्तुम् इच्छन्ति कः विषयः तेषां जिज्ञासायाः विषयो भवति इत्युक्तौ संदिग्धं संदिग्धः अर्थः भवति जिज्ञासा विषयो भवति यत्तु असंदिग्धं तत् न प्रेक्षावत् प्रतिपित्सा गोचरः एवमेव अपरं वर्तते अप्रयोजनं यस्य विषयस्य ज्ञानेन किमपि प्रयोजनं नास्ति तदपि न विचार्यते यद् विचार्यते तत् सप्रयोजनम् यस्य अर्थस्य विचारेण किमपि प्रयोजनं नास्ति निष्प्रयोजनम् अथवा अप्रयोजनं प्रयोजनं यस्य नास्ति तत् अप्रयोजनम् तदपि प्रतिपित्सागोचरः न भवति जिज्ञासा विषयः न भवति एवञ्च द्वयम् उक्तम् यः विषयः न संदिग्धः सः न विचार्यते न संदिग्धः इत्युक्तौ निश्चित इत्येव अर्थः यः विषयः न संदिग्धः इत्युक्तौ निश्चितो वर्तते तत्र सः जिज्ञासा विषयो न भवति यत् असंदिग्धम् अप्रयोजनं च न तत् प्रेक्षावत् प्रतिपित्सा गोचरः तत्र व्याप्तिद्वयमुक्तम् उभयत्रापि दृष्टान्तः वक्तव्यः प्रथमतः यस्मिन्नर्थे संदेहो नास्ति सः न जिज्ञास्यते इत्यत्र दृष्टान्तः उच्यते यथा समनस्केन्द्रियसन्निकृष्टः स्फीतालोकमध्यवर्ती घटः यः विषयः स्फुटतया अस्माभिर्ज्ञायते सः नैव सन्देहस्य विषयो भवति यथा अस्माकं पुरतः कश्चन घटः अस्ति तर्हि तस्मिन् घटे कोऽपि विचारः न क्रियते ज्ञातः वर्तते सः कदाचिदेवं स्यात् घटः अस्ति चेदपि अस्य मनः एव अन्यत्र आसीत् अतः न ज्ञातम् अथवा अस्य इन्द्रियमेव अन्यथा आसीत् इन्द्रिये द्रष्टुं सामर्थ्यं नासीत् अथवा मनः वर्तते इन्द्रियमपि वर्तते किन्तु आलोक एव नास्ति प्रकाश एव नास्ति तदानीमपि घटः इति न ज्ञायते आलोकः अस्ति चेदपि स्फुटम् आलोकः नास्ति मन्दालोकः वर्तते तदानीमपि ज्ञानं न जायते एतानि स्थलानि व्यावर्तयितुम् इमानि विशेषणानि प्रयुक्तानि
समनस्केन्द्रिय सन्निकृष्टः स्फीतालोक मध्यवर्ती घटः। तस्य इन्द्रियं वर्तते, मनः अपि तस्मिन् अर्थे व्यापृतम्, अर्थात् सः पुरुषः अन्यमनस्कः नास्ति। स्फीतः आलोकोऽपि वर्तते, एवञ्च घटदर्शनार्थं यावती सामग्री अपेक्षिता सा सर्वापि वर्तते। वर्तते चेद् अवश्यम् अयं घटः इति ज्ञानं जायते एव, तत्र सन्देहः एव नास्ति। अतः अत्र जिज्ञासा नास्ति। एवमेव स्थलान्तरं प्रदर्श्यते करटदन्तः इति। यस्य अर्थस्य ज्ञानेन प्रयोजनं नास्ति सोऽपि न जिज्ञास्यते। करटः काकः, काकदन्तपरीक्षा इति अन्यत्र प्रसिद्धं। कोऽपि काकस्य दन्ताः कति इति परीक्षणं न करोति। कुतः न करोति इति चेत् तेन कर्मणा किमपि प्रयोजनं नास्ति। तर्हि प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। प्रयोजनरहितम् इदं कर्म, अतः प्रयोजनाभावात् करटदन्ताः जिज्ञासा विषयः न भवति। एवञ्च व्याप्तिः उक्ता आसीत्। कथं व्याप्तिः इत्युक्तौ, यः अर्थः विचार्यते सः संदिग्धो भवति। एवमेव यस्य अर्थस्य विचारेण प्रयोजनं वर्तते सोऽपि जिज्ञासा विषयो भवति। एतद्विपरीततया, तदा विपरीतव्याप्तिः कथं भवति इति चेत्, यः न संदिग्धः सः न विचार्यते। यः विचार्यते सः संदिग्धः, यः न संदिग्धः सः न विचार्यते। यथा स्फीतालोकमध्यवर्ती घटः इति एका व्याप्तिरुक्ता। पुनश्च यस्य प्रयोजनं नास्ति सोऽपि अर्थः न विचार्यते, यथा करटदन्तः। यद्विचार्यते तत् सप्रयोजनम्, यस्य प्रयोजनं नास्ति सः विचारविषयो न भवति इति। तथा चेदं ब्रह्म, इदं किमर्थम् इह उच्यते इत्युक्तौ, प्रकृते यत् जिज्ञास्यत्वेन अभिमतं सिद्धान्तिनः तत् नैव संदिग्धं न वा सप्रयोजनं। सन्देहप्रयोजनयोरभावात् इदं न जिज्ञास्यम् इति। तथा चेदं ब्रह्म इति व्यापकविरुद्धोपलब्धिः। व्याप्तिः उक्ता आसीत् यद्विचार्यते तत् संदिग्धम् इति। तस्य अभावः, अर्थात् अत्र व्यापकम् आसीत् सन्दिग्धत्वं, तस्य अभावात्, व्यापकस्य सन्दिग्धत्वस्य अभावात् व्याप्यस्य विचार्यस्य अभावः, व्यापकस्य सन्दिग्धत्वस्य अभावात् व्याप्यस्य विचार्यत्वस्य अभावः। एवमेव अपरत्र व्यापकस्य प्रयोजनस्य अभावात् व्याप्यस्य विचार्यत्वस्य अभावः इति। उभयतापि व्यापकाभावात् व्याप्याभावः। कथं भवति? प्रथमं व्यापकस्य सन्दिग्धत्वस्य निवृत्तौ व्याप्यं विचार्यत्वं निवर्तते। व्यापकस्य सप्रयोजनत्वस्य निवृत्तौ व्याप्यं विचार्यत्वं निवर्तते। इदानीं पूर्वपक्षिणा इदं वक्तव्यं, ब्रह्म कथं न संदिग्धं, ब्रह्म निश्चितमिति कथम् उच्यते? एकः प्रश्नः। तथैव ब्रह्मज्ञानेन प्रयोजनं नास्ति निष्प्रयोजनम् इति कथम् उच्यते? इदं द्वयं पूर्वपक्षिणा सम्प्रति उपपादनीयमस्ति। प्रथमतः ब्रह्म कथं न संदिग्धम् इत्युपपादयति। तथा हि बृहत्वात् ब्रह्मणत्वाद्वात्मैव ब्रह्मेति गीयते। एकस्य श्लोकस्य कश्चन भागः अत्र उदाह्रियते। ब्रह्म किं भवति? आत्मैव ब्रह्म।
आत्मा तो जीव जीव कथम ब्रह्म सैत न चिंतनीय जीव ब्रह्म भवितुम अर्हति कुतः तादृश गुणयोगात् गुणयोग योग उच्यते बृहत्वात् इदानीं ब्रह्म शब्दः बृहि वृद्धौ इति धातोः निष्पन्नः इति प्रसिद्धम् बृहत्त्वं ब्रह्मणि वर्तते वर्तता नाम जीवोपि व्यापकः इत्येव प्रायः प्राचीनानां वेदान्तानां वेदान्तिनां सिद्धान्तः अतः जीवस्य व्यापकत्वं व्यापकत्वात् बृहत्त्वात् बृहत्त्वात् जीवः ब्रह्म बृहत्त्वगुणयोगात् जीवः ब्रह्म एकम् द्वितीयमुच्यते ब्रह्मणत्वाद्वा ब्रह्मणत्वं नाम परिणमयितृत्वं यदा आत्मा देहे तिष्ठति तदा देहे जायते अस्ति वर्धते परिणमते क्षीवर्धते क्षीयते अपक्षीयते नश्यति इति विकाराः जायन्ते इमे विकाराः कदा जायन्ते यदा आत्मा शरीरे तिष्ठति तर्हि शरीरस्य अयं परिणामः कथं जातः परिणमयिता कः इति चेत् आत्मा इदमेव ब्रह्मणं परिणमयितृत्वं तथा च ब्रह्मणत्वादपि आत्मा अर्थात् जीवः ब्रह्म बृहत्वाद् ब्रह्मणत्वाद्वात्मैव ब्रह्मेति गीयते अतः इदानीम् आत्मा प्रसिद्धश्चेत् ब्रह्मापि प्रसिद्धम् इत्येव आयाति अस्तु तर्हि आत्मा प्रसिद्धः इति कथम् उच्यते इति चेत् तदप्युपपाद्यते आत्मा लोके प्रसिद्ध एव सचायम् आत्मा सचायम् आतीतपतङ्गेभ्यः आचदेवऋषिभ्यः प्राणभृन्मात्रस्य इदङ्कारास्पदेभ्यो देहेन्द्रियमनोबुद्धिविषयेभ्यो विवेकेन अहम् इति असंदिग्ध अविपर्यस्त अपरोक्षानुभवसिद्ध इति न जिज्ञासास्पदम् एवं वदति पूर्वपक्षी आत्मा सर्वेषामपि प्रसिद्धः अग्रे भाष्यकार्यमुच्यते अन्यस्मिन् प्रसङ्गे सर्वो हि आत्मास्तित्वं प्रत्येति न नाहमस्मि इति यदि हि लोके न आत्मा अस्तित्वप्रसिद्धिः स्यात् सर्वो लोकः नाहमस्मि इति प्रतीयात् इति वदन्ति तत् अन्यस्मिन् स्थले तत्सदृशमिदं वर्तते पूर्वपक्षी स्वपक्षानुगुण्येन इदं कथयति आत्मा सर्वेषामपि प्रसिद्धः न केवलं मनुष्याणां सर्वेषामपि प्राणिनाम् आत्मा प्रसिद्धः कथं सचायम् आतीतपतङ्गेभ्यः आचदेवऋषिभ्यः यावन्तः जीवाः भवन्तु कीटाः पतङ्गाः एवं निकृष्टाः जीवाः यावन्तः भवन्तु अथवा आचदेवऋषिभ्यः देवऋषयो वा भवन्तु एवञ्च देवाः ऋषयः मनुष्याः कीटाः पतङ्गाः यावन्तः जीवास्सन्ति सर्वेषामपि अहम् इत्यनुभवो वर्तते मनुष्याश्चेत् भाषया वक्तुं शक्नुवन्ति अहमिति पशवः अथवा अन्ये कीटाः अन्ये जीवाः वक्तुं न शक्नुयुः किन्तु तेषामपि अहम् इत्यनुभवः वर्तते एव सचायम् आकीटपतङ्गेभ्यः आचदेवऋषिभ्यः प्राणभृन्मात्रस्य यः कोऽपि वा सः प्राणभृत् प्राणी तस्य अयम् अनुभवः वर्तते स च इदङ्कारास्पदेभ्यो देहेन्द्रियमनोबुद्धिविषयेभ्यो विवेकेन आत्मा अनुभवः अस्ति इति कथम् अहम् इति अनुभवः जायतान्नाम तस्मिन् अनुभवे देहो वा इन्द्रियं वा मनः बुद्धिः यः कश्चन विषयो भवितुमर्हति आत्मा तस्मिन् अनुभवे विषयः इति कथम् इति शङ्का स्यात् तदर्थमिदमुच्यते तथा न देहे देहादिभ्यः विवेकेन आत्मानं जानाति देहे वा इन्द्रिये वा इति न तेभ्यः सर्वेभ्यः विवेकेन पार्थक्येन आत्मन्येव अहं शब्दं
जीवाः प्रयुञ्जते देहेन्द्रिय मनोबुद्धि विषयेभ्यः विवेकेन अहम् इति असंदिग्ध अविपर्यस्त अपरोक्षानुभव सिद्धः। अहम् इत्यनुभवः सर्वेषां जायते, तत्र कस्यापि संदेहो नास्ति। स्वात्मनि कस्यापि संदेहो न भवति। अन्यत् किञ्चिद्वस्तु अस्ति न वा इति संदेहो जायेत, अथवा अन्यद्वस्तु वर्तते अन्यादृशं ज्ञानं जायते, विपर्ययः मिथ्याज्ञानम् इत्युच्यते। स्वभिन्नेषु वस्तुषु एवं रीत्या संशयो वा विपर्ययो वा जायेत, किन्तु स्वात्मनि कदापि कस्यापि संदेहो न जायते। अतः अयम् असंदिग्धः अनुभवः पुनश्च असंदिग्ध अविपर्यस्त इत्युक्तौ आत्मा कदापि विपर्ययस्य मिथ्याज्ञानस्य विषयो न भवति। असंदिग्ध अविपर्यस्त अपरोक्षानुभवः। इदानीं पर्वते वह्निः अस्ति इति जानीयात्, किन्तु तं वह्निम् अयम् अपरोक्षतया न जानाति, परोक्षतया जानाति। किन्तु आत्मानं तु न तथा। अहमिति अहम् आत्मा सर्वदा अपरोक्षानुभवविषये एव भवति। असन्दिग्धः अविपर्यस्तश्च यः अपरोक्षानुभवः तस्मिन् अनुभवे आत्मा विषयः। यदि सन्देहः स्यात् आत्मनि, यदि वा विपर्ययः स्यात्, तदा एव न भवेत्। तद्विवृणोति ग्रन्थकारः, न हि जातु कश्चिदत्र सन्दिग्धे अहं वा नाहं वा इति। कस्यापि देवदत्तः इति चिन्त्यतां, तर्हि देवदत्तस्य कदापि, देवदत्तः कुत्र गतः, देवदत्तः अहं वा अन्यो वा इति संशयो न जायते। एवमेव अहं देवदत्तो नास्मि, अहं यज्ञदत्तोऽस्मि इति कस्यचित् स्वस्मिन् विपर्यासः न जायते। तर्हि न हि जातु कश्चिदत्र सन्दिग्धे, कश्चिदपि अस्मिन् विषये न सन्दिग्धे संशयवान् न भवति। अहं वा नाहं वा इति, अहं वा नाहं वा, अहम् अहं वा उत अन्यो वा इति कस्यचित् बुद्धिमतः एवंविधः संशयः न जायते। न च विपर्यसति अहमेव न, अहम् अहम् अहमेव न इति। यथा कदाचित् भूतले घटो भवति, केनापि कारणेन भूतले घटो न ज्ञातः, तर्हि भूतले घटो नास्ति, घटाभावः अस्ति इति विपर्यज्ञानं जायेत, स्वस्मिन् तथा न भवति। इदानीं मध्ये सिद्धान्ती एकं प्रश्नं पृच्छति। सिद्धान्तिनः इयं शङ्का, न च अहं कृशः स्थूलः गच्छामि इत्यादि देहधर्मसामानाधिकरण्यदर्शनात् देहालम्बनोऽयं देहालम्बनोऽयम् अहङ्कार इति साम्प्रतम्। एवं शङ्कते देहादिभ्यः विवेकेन आत्मानं न जानाति। आत्मानुभवः वर्तते, किन्तु देहाद्व्यतिरिक्ततया, देहाद्व्यतिरिक्ते आत्मनि अहं शब्दं प्रयुञ्जते इति न, किन्तु देहे एव लोकः आत्मशब्दं प्रयुङ्क्ते। कथम्? अहं कृशः, एवम् अहं स्थूलः, अहं गच्छामि इत्येवं लोके व्यवहारः प्रसिद्धः। तदानीम् एते अनुभवाः परिशीलनीयाः। अहं कृशः इत्युक्तौ कृशत्वं कुत्र अस्ति? कृशत्वम् आत्मनि अस्ति इति न कोऽपि वदति, पूर्वपक्षी वा सिद्धान्ति वा। तर्हि कृशत्वं कुत्र अस्ति? कृशत्वं देहे अस्ति। तर्हि मम देहः कृशः इति तेन वक्तव्यम् आसीत्, किं वदति? अहं कृशः इति। तथा च कृशत्ववान् देहः, तस्मिन् कृशत्वविशिष्टे अहं शब्दं प्रयुङ्क्ते चेत् तर्हि देहे अहं शब्दं प्रयुङ्क्ते इत्यर्थः। एवं स्थूलत्वविशिष्टे अहं शब्दप्रयोगश्चेत् तर्हि स्थूलत्वविशिष्टे देहे प्रयुज्यते इत्येव। एवं गच्छामि, अहं गच्छामि इत्युक्तौ मम देहः गच्छति इति खलु वक्तव्यम्। अतः पूर्वपक्षोक्तरीत्या
देहा द्विवेकेन आत्मानं जानाति तर्हि कथं व्यवहारयेत् मम देहः गच्छति तथा न प्रयुङ्क्ते किन्तु अहं गच्छामि तर्हि गमनाश्रयः देहः गमनाश्रये अहं शब्दप्रयोगात् देहे अहं शब्दप्रयुक्तः देहमेव सः लौकिकः आत्मा इति जानाति इति सिद्धान्तिना शङ्का कृता अस्याः शङ्कायाः समाधानम् इदानीं पूर्वपक्षिणा वक्तव्यम् अत्र पूर्वपक्षी किं वदति इति पश्यामः देहालम्बनोऽयम् अहङ्कारः इति साम्प्रतं साम्प्रतं नाम युक्तं न च इति आरब्धमस्ति एवञ्च इदं न साम्प्रतं न युक्तम् इति सिद्धान्तिना शङ्का कृता पूर्वपक्षी वदति तथा न कुतः तदालम्बनत्वे हि अस्तु भवदुक्तरीत्या तादृश अनुभवे देहः विषयः देह एव आलम्बनम् अर्थात् देह एव विषयः इति स्वीकुर्मः किन्तु इदं भवितुं नार्हति यतः एवम् अनुभवः लोके वर्तते योऽहं बाल्ये पितरौ अन्वभूवं स एव इदानीं स्थाविरे प्रणतॄन् अनुभवामि इति प्रतिसन्धानं न भवेत् कश्चित् पुरुषः इदानीं वृद्धः अस्ति स्थविरः सः स्वस्य बाल्यकालादारभ्य इदानीन्तनं सर्वं स्मरति स्मरन् वदति यः अहं बाल्ये पितरौ अन्वभवं मम बाल्यकाले पितरौ आस्ताम् मया पिता वा माता वा अयिता उभौ दृष्टौ एवञ्च अहं पितरौ माता च पिता च पितरौ अहम् अन्वभवं बाल्यकाले इदानीं तु पितरौ न अनुभवामि अर्थात् पितरौ न पश्यामि किन्तु इदानीम् अहं स्थविरोऽस्मि मम पुत्रः जातः अत एव पौत्रोऽपि जातः इदानीं पौत्रान् पश्यामि अस्तु अयम् अनुभवः अत्र किमर्थमुक्तः इति चेत् बाल्यकाले एकं शरीरमासीत् तच्छरीरम् इदानीं नास्ति इदानीं नाम स्थविरावस्थायां बाल्यकाले विद्यमानं शरीरम् अन्यत् एवं स्थविरस्य शरीरम् अन्यत् उभयत्र शरीरभेदः अस्ति शरीरभेदे सत्यपि आत्मानम् अनुवर्तमानं स्मरति यदि शरीरमेव आत्मा स्यात् तर्हि बाल्ये विद्यमानस्य शरीरस्य जरायाम् अभावात् शरीराद् भेदेन सह आत्मानं जानाति अत एव शरीरे विद्यमानेपि शरीरे व्यावर्तमानेपि अथवा शरीरयोः व्यावर्तमानयोः शरीरेषु वा व्यावर्तमानेषु आत्मा कश्चिदनुवर्तते तम् आत्मानम् अयं जानाति इत्येव वक्तव्यम् यतः शरीरं भिद्यते अथवा शरीराणि भिद्यन्ते आत्मा तु अनुवर्तते तद्विवृणोति न हि बालस्थविरयोः शरीरयोः अस्ति मनागपि प्रत्यभिज्ञानगन्धः येन एकत्वम् अध्यवसीयेत बालस्य शरीरं यत् तदेव वार्धक्ये अस्ति इति कोऽपि वक्तुं न शक्नोति शरीरं दृष्ट्वैव ज्ञायते तत्तु अन्यदासीत् एतत्तु अन्यत् न हि बालस्थविरयोः शरीरयोः अस्ति मनागपि प्रत्यभिज्ञानगन्धः तदेवेदं शरीरम् इति यदि प्रत्यभिज्ञानं स्यात् तर्हि इदम् एकम् इति वक्तुं शक्यते यथा अन्यत्र उच्यते सोऽयं देवदत्तः इति प्रत्यभिज्ञानेन तस्मिन् देशे तस्मिश्चकाले यः देवदत्तः अस्मिन् देशे अस्मिश्चकाले यः देवदत्तः एतौ उभौ अभिन्नौ इति प्रत्यभिज्ञानबलात् वक्तुं शक्यते किन्तु तथा प्रत्यभिज्ञानं प्रकृते भवितुमेव नार्हति
वृत्तिविज्ञानस्य गन्धः लेशोपि नास्ति येन एकत्वम् अध्यवसीयेत निश्चीयेत तस्मात् एतावता एका व्याप्तिर्गृहीता भवति का व्याप्तिः इति चेत् तां व्याप्तिं दर्शयति पूर्वपक्षी येषु व्यावर्तमानेषु यदनुवर्तते तत्तेभ्यो भिन्नं यथा कुसुमेभ्यः सूत्रम् यदा एकां पुष्पमालां पश्यामः तदा इदं ज्ञायते तस्यां मालायाम् अनेकानि पुष्पाणि भवन्ति एकैकमपि पुष्पं भिद्यते किन्तु सर्वत्रापि एकमेव सूत्रम् अनुवृत्तम् अस्ति सूत्रम् अनुवर्तते पुष्पाणि व्यावर्तन्ते तत्र सूत्रम् अन्यत् पुष्पाणि अन्यानि इत्यपि दृष्टम् यदा अपरं पुष्पं भवति तत्र अन्यत् प्रथमं पुष्पं नास्ति एवं द्वितीयं तृतीयं यद्वा भवतु पुष्पं सर्वत्रापि पुष्पाणि भिद्यन्ते सूत्रं तु अनुगतं तथा च पुष्पेषु अनुवर्तमानेषु पुष्पेषु व्यावर्तमानेषु अनुवर्तमानं यत् सूत्रं तत् पुष्पेभ्यः भिन्नं येषु व्यावर्तमानेषु व्याप्तिः इयं येषु व्यावर्तमानेषु यदनुवर्तते तत्तेभ्यो भिन्नं यथा कुसुमेभ्यः सूत्रं बहुत्र अयं न्यायः उदाह्रियते अस्य अयमेव अर्थः व्यावर्तमानम् अन्यत् अनुवर्तमानम् अन्यत् अत एव वयं वेदान्तेपि अन्यत्र जागृत् स्वप्नः सुषुप्तिः इति एताः तिस्रः अवस्थाः यदा जाग्रदवस्था न तदा स्वप्नः यदा च स्वप्नः तदा न जाग्रत् एवं स्वप्न सुषुप्त्योरपि विषये किन्तु जाग्रति वा स्वप्ने वा सुषुप्तौ वा सर्वास्वप्यवस्थासु एकः अनुवर्तते सः आत्मा अत एव आत्मा न जाग्रत् न स्वप्नः न वा सुषुप्ति एवञ्च अनेन न्यायेन अथवा अनेन नियमेन प्रकृते इदं सिद्धं शरीराणि व्यावर्तन्ते किन्तु आत्मा अनुवर्तते तस्माद् आत्मा शरीरेभ्यः अथवा शरीरादिभ्यः भिन्नः आत्मा शरीरेभ्यो भिन्नः शरीरेषु व्यावर्तमानेष्वपि अनुवर्तमानत्वात् यः येषु व्यावर्तमानेषु अनुवर्तते सः तेभ्यो भिद्यते यथा कुसुमेभ्यः सूत्रम् इति उदाहरणम् उक्तमेव अस्ति तथा च बालादिशरीरेषु व्यावर्तमानेष्वपि परस्परं व्यावर्तमानेष्वपि अहङ्कारास्पदम् अनुवर्तमानम् अहं प्रत्ययस्य विषयः यः अहम् आत्मा सः तेभ्यो भिद्यते तेभ्यः शरीरेभ्यः भिद्यते अत्र इतोपि अन्याः युक्तयः उच्यन्ते कुत इत्युक्तौ यदिदं स्थलं प्रदर्शितं बालशरीरम् अन्यत् स्थविरशरीरम् अन्यदिति अत्र काचित् अनुपपत्तिः भवितुमर्हति कथञ्चित् बाल्यकाले विद्यमानमेव शरीरं यत् उत्पन्नं शरीरं तदेव बाल्ये यौवने अनन्तरं स्थविरे इत्येवम् अनुवर्तते शरीरं भिन्नमिति न शरीरस्यैव परिणामभेदाः अतः परिणामे सति तदेव वस्तु अनुवर्तते अत्र पूर्वतनम् अन्यत् इदानीन्तनम् अन्यत् इति तथा भेदः वक्तुं परिणामवादे न शक्यते तेन कथञ्चित् बालस्थविरयोः शरीरम् एकम् इति वक्तुं शक्येत् अतः इदानीं स्थलान्तरं गृह्णाति पूर्वपक्षी अपि च स्वप्नान्ते दिव्यं शरीरभेदमास्थाय तदुचितान् भोगान् भुञ्जान एव प्रतिबुद्धः मनुष्यशरीरमात्मानं पश्यन् नाहं देवः मनुष्य एवेति देवशरीरे बाध्यमानेपि देवशरीरे बाध्यमानेपि अहमास्पदम् अबाध्यमानं
शरीराद् भिन्नं प्रतिपद्यते। स्थलांतरमिदं कश्चित् मनुष्यः जागृति मनुष्यः स्वप्नकाले सः आत्मानं देवं मन्यते। इदानीं जागृत्काले तस्य मनुष्यशरीरं वर्तते, किन्तु स्वप्नकाले दिव्यं शरीरं तेन प्राप्तं। स्वप्नान्ते अन्तशब्दः अवस्थावाची, स्वप्नान्ते स्वप्नावस्थायां दिव्यं शरीरभेदमास्थाय। शरीरभेदं नाम भिद्यते इति भेदः, शरीरविशेषः इत्यर्थः। दिव्यं नाम देवोचितं शरीरभेदम् आस्थाय प्राप्य तदुचितान् भोगान् भुञ्जान एव। अर्थात् यथा मनुष्यः सोचितान् भोगान् अनुभवति, तद्वत् देवोऽपि अथवा भोग्यम् अयम् अनुभवति। एवं सति प्रतिबुद्धः श्रूयते महोदय। श्रूयते खलु? प्रतिबुद्धः मनुष्यशरीरमात्मानं पश्यन् अहं नाहं देवो मनुष्य एवेति देवशरीरे बाध्यमानेति अहमास्पदं बाध्यमानं शरीराद्भिन्नं प्रतिपद्यते। एवमस्ति स्वप्नकाले तेन देवोचितः भोगः अनुभूतः, स्वप्नस्तु अनन्तरं बाध्यते। प्रतिबोधे सति प्रतिबुद्धः सन् पश्यति इदानीं दिव्यं शरीरं नास्ति, मनुष्यशरीरमात्मानं पश्यन् मनुष्यस्य शरीरं यस्य सः मनुष्यशरीरः तम् आत्मानं मनुष्यशरीरं पश्यन् अहं न देवः मनुष्य एव इति देवशरीरे बाध्यमाने। इदानीं पूर्वपक्षी किमर्थमिदम् उदाहरति इत्युक्तौ देहाद् भेदेन आत्मानं जानाति इति वक्तुं। देह एव आत्मा चेत् तर्हि स्वप्नकालिकः देवः, देहः इदानीं जाग्रद्दशायां नास्ति। यस्मादयं देहाद् भेदेन आत्मानं जानाति तेन स्वप्नशरीरं तु बाधितं, बाधितमपि स्वप्नशरीरम्, आत्मा तु अबाधितः अनुवर्तते। पूर्वम् अहं देवशरीरः आसम्, इदानीमहं मनुष्यशरीरोऽस्मि। देहः भिन्नः, देहः बाध्यते। इदानीं स्वप्नकाले यदासीत् दिव्यं शरीरं तद् बाधितं, किन्तु आत्मा अनुवृत्तः, आत्मानम् अबाध्यं पश्यति। योगौ नाहं देवः मनुष्य एवेति देवशरीरे बाध्यमानेऽपि अहमास्पदम् अबाध्यमानं शरीराद्भिन्नं प्रतिपद्यते। यदि शरीरमेव आत्मा स्यात् तर्हि शरीरस्य बाधितत्वे अहमर्थोऽपि बाधितः स्यात्, अहमर्थस्तु न बाध्यते। तस्मात् शरीरादहमर्थः अर्थात् आत्मा भिन्नः। पुनः अन्यां युक्तिं दर्शयति, अपि च योगौ व्याघ्रः शरीरभेदेऽप्यात्मानमभिन्नम् अनुभवतीति न अहङ्कारालम्बनं देह। योगशास्त्रे इयं काचित् प्रक्रिया प्रसिद्धा, कायव्यूहः इत्युच्यते। योगी स्वयोगैश्वर्या युगपत् विद्यमाने एव शरीरे शरीरान्तराणि बहूनि स्रष्टुं शक्नोति। आत्मनो वै शरीराणि बहूनि भरतर्षभ इति महाभारतस्य श्लोकाः देवताधिकरणभाष्ये उदाहृताः। आत्मनो वै शरीराणि बहूनि भरतर्षभ। योगी कुर्यात् बलं प्राप्य तैश्च सर्वैर्महीं चरेत्।
प्राप्नुयान् विषयान् कैश्चित् कैश्चित् उग्रं तपश्चरे संहारे च पुनस्तानि सूर्यो रश्मिगणानिव इति श्लोकद्वयं तत्र अस्ति। एवम् अन्यत्रापि एतादृशाः श्लोकाः सन्ति। विषयः प्रसिद्धः, योगी बहूनि शरीराणि प्राप्नोति। स च योगी कश्चित् योगव्याघ्रः, नाम योगबलेन कृत्रिमं व्याघ्रशरीरं सृष्ट्वा तत्र अहम् इति आत्मानम् अनुभवन् शरीरभेदेपि, शरीरमिदानीं मनुष्यशरीरमेकं व्याघ्रशरीरमेकम् इति द्वयं वर्तते, आत्मा तु उभयत्रापि एक एव। यदि शरीरमेव आत्मा स्यात् तर्हि शरीरभेदे सति एकमेव, उभयस्मिन्नपि शरीरे एकमेव आत्मानं सह न अनुसङ्गत्यात्। एच एतैः इदं ज्ञायते यत् देहात् भिन्नः आत्मा, आत्मा देहात् भिन्नः, न केवलं भिन्नः अपि तु भेदेन सर्वोऽपि लोकः। पूर्वं लौकिकाः उक्ताः, इदानीं योगी अपि उक्तः, सर्वेपि देहात् भेदेन आत्मानं जानन्ति। इतः परम् अत एव न इन्द्रियाण्यप्यस्य आलम्बनम्। अस्तु, अहं प्रत्ययस्य विषयः देहः मास्तु, इन्द्रियम् आत्मा। चार्वाकदर्शने अनेके पक्षाः भवन्ति, तत्र देहः आत्मा इति कश्चित् पक्षः, इन्द्रियम् आत्मा, इन्द्रियाणि आत्मा इत्येवम् अनेके पक्षाः भवन्ति। ते च पक्षाः तत्तद्ग्रन्थे निराक्रियन्ते। इदानीं पूर्वपक्षिणा इदम् उपपादनीयमस्ति, देहाद्भेदेन यथा आत्मानं जानाति सर्वोऽपि लोकः, एवम् इन्द्रियात् अथवा इन्द्रियेभ्यः अपि आत्मानं भेदेन जानाति। कथम् इत्युक्तौ इयं पङ्क्तिर्वर्तते, अत एव न इन्द्रियाणि अपि अस्य आलम्बनम्, अहं प्रत्ययस्य विषयः इन्द्रियाण्यपि भवितुं नार्हन्ति। युक्तेरेव, अत एव इत्युक्तौ तां युक्तिं पुनः स्फुटयति, इन्द्रियभेदेपि योऽहमद्राक्षं स एव एतर्हि स्पृशामि इत्यहमालम्बनस्य प्रत्यभिज्ञानात्। इन्द्रियम् आत्मा इति यदि मन्येत तर्हि तत्र अनेकाः बाधिकाः सन्ति। इन्द्रियमात्मा चेत् किम् इन्द्रियमात्मा, चक्षुरिन्द्रियं वा श्रोत्रेन्द्रियं वा अथवा अन्यद्वा, किम् इन्द्रियम् आत्मा इति निश्चेतुं न शक्यते। किन्तु सर्वोऽपि जनः इन्द्रियम् उक्तरीत्या भिद्यते चेदपि इन्द्रियेभ्यः भेदेन आत्मानं जानाति। कथं जानाति? प्रत्यभिजानाति। योऽहम् अद्राक्षं, योऽहं पूर्वं किञ्चिद् वस्तु घटं पटं वा अन्यद्वा, अहम् अद्राक्षं दृष्टवान् स एव एतर्हि इदानीं स्पृशामि, पूर्वम् अहं दृष्टवान् तम् अर्थम् इदानीं स्पृशामि। दृष्टवान् इत्युक्तौ दर्शने करणमासीत् चक्षुरिन्द्रियम्, इदानीं स्पृशति तर्हि स्पर्शने करणं वर्तते त्वगिन्द्रियं, तथा च इन्द्रियं भिन्नम्। इन्द्रियभेदे सत्यपि अहमित्येकमेव आत्मानं प्रत्यभिजानाति, तेन इन्द्रियाण्यपि न आत्मा इति ज्ञायते। विषयेभ्यस्त्वस्य विवेकः स्थवीयानिव, देहः न आत्मा, इन्द्रियाणि न आत्मा, तर्हि घटपटादि विषयाः किम् आत्मा भवितुम् अर्हन्ति वा इति चेत् एतत् न पुनर्वक्तव्यं। घटः पटः अन्यो वा विषयः सुतराम् आत्मा भवितुं नार्हति। विषयत्वादेव बुद्धिमनसोश्च, तर्हि बुद्धिः आत्मा, मनः आत्मा न, बुद्धिमनसोश्च कर्णयोः, बुद्धिः मनः वा आत्मा कुतो न भवति इति चेत् तदुभयं करणम्, अन्तःकरणम् इत्येव प्रसिद्धम्। करणम् अन्यत्, कर्ता अन्यत्, कर्तुः साधकतमं करणं भवति। देवदत्तः परशुना वृक्षं चिनत्ति, देवदत्तः छेदनक्रियायां कर्ता।
परशुः करणम्। एवञ्च अत्र करणं भिन्नं कर्ता भिन्नः इति स्फुटं ज्ञायते। एवं सर्वत्रापि यद्यत् करणं तत्सर्वं न कर्तृ इति ज्ञायते। तथा च बुद्धिर्वा मनः वा यस्मात् करणं तस्मात् न आत्मा। बुद्धिमनसोश्च करणयोः अहंकर्ता अनुभवः कथं वर्तते? अहंकर्ता अहं करणम् इति कस्यापि अनुभवो नास्ति। अहं करणमिति चेत् तर्हि करणं बुद्धिः मनः इति वा, किन्तु अहं कर्ता, यः कर्ता करणेभ्यः भिन्नः, सः कर्ता अहमस्मि इति कर्तृप्रतिभासप्रख्यान आलम्बनत्व अयोगः। अतः कर्तृप्रतिभासप्रख्यान नाम कर्तृ विषयक अनुभवव्यः शब्दः, प्रख्यानं शब्दः जनयति, तस्य आलम्बनं भवितुं नार्हति। अतः आलम्बनत्व अयोगः। कृशोहमन्दोहम् इत्यादयश्च प्रयोगा। यदि देहादिभ्यः, एतावता इदमुक्तमस्ति, देहादिभ्यः भेदेन सर्वोऽपि लोकः आत्मानं जानाति। अतः देहादिभ्यः विविक्तः यः, तस्मिन् आत्मनि अहं शब्दं प्रयुङ्क्ते। किन्तु अनुभवः अन्यादृशोऽपि वर्तते। कथम् इति चेत् अहं स्थूलः, अहं स्थूलः इति यदा उच्यते, स्थूलत्वं कुत्र अस्ति इति विचार्यमाणे प्रागेव उक्तमस्ति स्थूलत्वं कृशत्वं वा आत्मनि नास्ति, कुत्र अस्ति? देहे वर्तते। तर्हि अनुभवः कथं स्यात्? यः देहादिभ्यः विवेकेन आत्मानं जानाति तेन एवं वक्तव्यं, मम देहः स्थूलः अथवा मम देहः कृशः इति वक्तव्यं। तथा तु न वक्ति, अहं स्थूलः अहं कृशः। तेन इदम् अवगम्यते, सः देहमेव आत्मानं मन्यते। इयं शङ्का पूर्वं सिद्धान्तिना कृता आसीत्, इदानीं तस्याः समाधानम् उच्यते। तथा न, अहं स्थूलः अहं कृशः इति वा अयम् अनुभवः अथवा अनुभवजनकः शब्दप्रयोगः सोऽयं मुख्यो नास्ति। प्रयोगाः लोके बहुविधाः भवन्ति, अग्निर्माणवकः एवं सिंहो माणवकः इत्येवं प्रयोगाः लोकाः लोके क्रियन्ते। तत्र अग्निर्माणवकः इत्युक्तौ अग्निः माणवकः अनयोः अभेदः किल? अग्निः अन्यः, माणवकः अन्यः। तत्र तेजस्वित्वात् माणवके अग्निशब्दः प्रयुक्तः, एवं शौर्यादिगुणयोगात् माणवके सिंहशब्दः प्रयुज्यते। तथा च तथा मुख्यार्थगत कश्चित् गौणयोगादन्यत्र अन्यशब्दः प्रयुज्यते इत्यस्ति, तथा प्रयोगः अस्ति इत्येतावता तत्र तयोरभेदः इति तु न मन्तव्यम्। लोके एवं सत्यपि भेदे अभेदवाची शब्दः प्रयुज्यते इति दृष्टम्। तर्हि इमेपि प्रयोगाः असत्यप्यभेदे, अभेदे असत्यपि, देहा आत्मनोः अभेदे असत्यपि, न देह अन्यः आत्मा अन्यः इति भेदे सत्यपि। कथञ्चित् गौणप्रयोगः खलु, औपचारिकः प्रयोगः इति वाच्यते। मञ्चाः क्रोशन्ति इत्यादिवत् औपचारिका इति युक्तमुत्पश्यामः। अयं प्रयोगः अथवा एते प्रयोगाः गौणप्रयोगाः, तत्र भावकिकारैः कश्चित् दृष्टान्तः दीयते। मञ्चाः क्रोशन्ति, मञ्चस्थाः शिशवः क्रोशन्ति, आक्रोशं कुर्वन्ति, रोदनं कुर्वन्ति इत्युक्तौ तत्र मञ्चः अन्यः, मञ्चस्थः शिशुः अन्यः। एवं भेदे सत्यपि प्रयोगः कथं क्रियते? मञ्चाः क्रोशन्ति, प्रयोगः अस्ति इत्येतावता मञ्चस्य मञ्चस्थानाञ्च अभेदः इति न, तथा वक्तारोऽपि अनयोः अभेदं न मन्यन्ते। अतः सत्यपि भेदे यथा मञ्चाः क्रोशन्ति, अग्निः निर्माणवकः एवं
सिंहो माणवक इत्यादि प्रयोगाः तद्वदेव अहम कृशः अहम स्थूलः इत्यादावपि अहमर्थः आत्मा देहादिभ्यः अन्यः इति जानाति चेदपि अहम अग्निर्माणवकः इत्यादावि इत्यादिवत् अहम कृशः अहम स्थूलः इति लोकः प्रयुङ्क्ते तस्मात् तस्मात् इदंकारास्पदेभ्यो देहेन्द्रिय मनोबुद्धि विषयेभ्यो व्यावृत्तः स्फुटतर अहमनुभवगम्यः आत्मा संशयाभावाद् अजिज्ञास्य इति सिद्धम् एतावता इदं सिद्धं देहेन्द्रियादिभ्यः ये इदंकारास्पदा अर्थात् इदमिति शब्दगोचराः भवन्ति आत्मनि अहम् इति शब्दः प्रयुज्यते देहादौ इदं शब्दप्रयोगः अयम् इयम् इत्येवं रीत्या तथा च अहङ्कारास्पदत्वेन व्यवह्रियते आत्मा इदङ्कारास्पदया व्यवह्रियते देहः अन्यद्वा तेभ्यः इदङ्कारास्पदेभ्यः देहेन्द्रियमनोबुद्धिविषयेभ्यः आत्मा व्यावृत्तः आत्मा भिन्नः भिन्न इति लोके ज्ञायते स्फुटतर अहमनुभवगम्यः असन्दिग्ध अविपर्यस्त अपरोक्षानुभवे योऽयं विषयः आत्मा सः तेभ्यः शरीरादिभ्यः भिन्नः भिन्नः इति सर्वो लोकः जानाति उक्तरीत्या ज्ञातत्वादेव असन्दिग्धः असन्दिग्धत्वात् अजिज्ञास्यः आत्मा एवञ्च आत्मा आत्मैव ब्रह्म इति पूर्वमुक्तं तर्हि आत्मा न जिज्ञास्यः असन्दिग्धत्वात् ब्रह्म न जिज्ञास्यम् असन्दिग्धत्वात् इति एकः अनुमानप्रयोगः सिद्धो भवति अन्यश्च अप्रयोजनत्वाच्च कथम् आरब्धमासीत् यदसन्दिग्धम् अप्रयोजनम् इति आरब्धम् इदानीम् अप्रयोजनत्वम् उपपादनीयम् पूर्वपक्षिणा किमुक्तमासीत् यस्य अर्थस्य ज्ञानेन प्रयोजनं नास्ति सः अर्थः न जिज्ञास्यः इति तर्हि ब्रह्मणः ज्ञानेनापि किमपि प्रयोजनं नास्ति तस्मात् ब्रह्म न जिज्ञास्यः एवं भवति वा इति चेत् उपपादयति ब्रह्मज्ञानस्य किमपि प्रयोजनं नास्ति तथा संसारनिवृत्तिः अपवर्गः इह प्रयोजनं विवक्षितम् भवता सिद्धान्तिना अत्र प्रयोजनं किम् अभिमतमस्ति अपवर्गः मोक्षः मोक्षो नाम संसारनिवृत्तिः संसारनिवृत्तिः सा एव अपवर्गः त्वदभिमतं प्रयोजनं तच्च भवितुमेव नार्हति कुतः संसारः कदा निवर्तते इति चिन्तनीयं संसारश्च आत्मयाथात्म्य अननुभवनिमित्तः संसारः जीवस्य कथमागतः इति चेत् आत्मयाथात्म्य अनुभवः तस्य नास्ति यथार्थतया आत्मानं सः न जानाति आत्मनः याथात्म्य विषयक अज्ञानं तस्य वर्तते अज्ञानस्य सत्त्वादेव सः संसारोऽपि अनुवृत्तः अस्ति यदा तु आत्मनः याथात्म्यं ज्ञातं तेन आत्मयाथात्म्यज्ञानेन इदम् अज्ञानम् आत्मयाथात्म्य अज्ञानं निवर्तते तस्य निवृत्तौ तन्निमित्तः संसारोऽपि निवर्तते एवञ्च आत्मज्ञानं तेन आत्मनः अज्ञानस्य निवृत्तिः अज्ञाननिवृत्तौ तत्प्रयुक्तः संसारोऽपि निवर्तते इति त्वया सिद्धान्तिना वक्तव्यम् किन्तु संसारश्च आत्मयाथात्म्य अननुभवनिमित्तः आत्मयाथात्मज्ञानेन निवर्तनीयः इति अस्ति भवदभिमतमस्ति किन्तु सचेदयम् अनादिः अनादिना आत्मयाथात्म्यज्ञानेन सह अनुवर्तते यदि
ज्ञानेन संसारः निवर्तनीयः तर्हि तयोः विरोधो वक्तव्यः विरोधः भवितुम् अर्हति वा इति चेत् भवितुं नार्हति प्रवृत्तिः यतः संसारः अनादिः इति सर्वेषां सम्मतं स च संसारः सर्वदा एवमेव अनुवृत्तः अस्ति तस्य कोऽपि आदिः नास्ति अनादिः आत्मयाथात्म्यज्ञानं कथं वर्तते इति चेत् प्रागुक्तरीत्या आत्मयाथात्म्यज्ञानमपि सर्वे सर्वदा सर्वेषां प्राणिनां वर्तत अतः तदपि अनादि आत्मयाथात्म्यज्ञानमपि अनादि संसारोऽपि अनादि इदम् उभयमपि अनादितः सहैव अनुवृत्तं सहैव अनुवृत्तम् इत्यस्य कोऽर्थः तर्हि अनयोः सह अवस्थानं भवति न कोऽपि विरोधः अतः विरोधाभावात् तत् आत्मयाथात्म्यज्ञानं संसारं न निवर्ते विरोधे सति खलु निवर्त्यनिवर्तकभावः प्रकृते विरोध एव नास्ति सहैव अनादितः अनुवृत्तिरस्ति तथा च विरोधाभावात् आत्मयाथात्म्यज्ञानेन संसारो न निवर्तते कुतश्च आत्मयाथात्म्य अननुभवः पुनश्च इदमपि पुनः स्मारयति पूर्वोक्तं पूर्वपक्षी आत्मयाथात्म्य अनुभवो नास्ति इति कथं पूर्वं पूर्वपक्षिणा उक्तं सर्वेषामपि प्राणिनाम् आत्मयाथात्म्यज्ञानं वर्तते एव तर्हि आत्मयाथात्म्यस्य अनुभवो नास्ति इति कथम् आत्मयाथात्म्य अननुभवः अस्ति चेत् ज्ञानेन निवर्तेत तादृशः अननुभवः एव नास्ति न ह्यहम् इत्यनुभवादन्यत् आत्मयाथात्म्यज्ञानमस्ति आत्मयाथात्म्यज्ञानं नाम किम् अहम् इति असन्दिग्ध अविपर्यस्त अपरोक्ष अनुभव इव आत्मयाथात्म्यज्ञानं न च अहमिति सर्वजनेन स्फुटतर अहमनुभवसमर्थितः आत्मा सर्वजनेन इत्युक्तौ सर्वजनप्रसिद्धः स्फुटतरः स्फुटतर अनुभवसमर्थितः आत्मा पूर्वं देहेन्द्रियव्यतिरिक्तः स च देहेन्द्रियव्यतिरिक्तः इत्यपि पूर्वं दर्शितं देहेन्द्रियव्यतिरिक्ततया आत्मा अस्ति सर्वैः ज्ञायते स एव आत्मा एवञ्च आत्मा कः इत्युक्तौ देहेन्द्रियादिव्यतिरिक्तः आत्मा यः सर्वानुभवविषयः सः शक्यः उपनिषदां सहस्रैरप्यन्यथयितुम् अर्थादत्र सिद्धान्ते एवं शङ्क्येत अस्तु लोके आत्मा प्रसिद्धः भवतु नाम किन्तु लोकप्रसिद्धम् आत्मस्वरूपम् अन्यत् यदिह जिज्ञास्यत्वेन प्रकृतं वर्तते आत्मस्वरूपं तत्तु अन्यत् तत्तु औपनिषदम् एवञ्च औपनिषदम् आत्मस्वरूपम् अन्यत् अतः उपनिषदः किं कुर्वन्ति लोकप्रसिद्धम् आत्मस्वरूपम् अन्यथयन्ति यतः उपनिषदः परमप्रमाणभूताः लोके प्रसिद्धिर्या वा भवतु लोकप्रसिद्धम् आत्मस्वरूपं यादृशं वा भवतु तम् आत्मानम् अन्यथा कुर्वन्ति उपनिषदः इति चेत् तदा तत्र पूर्वपक्षी वदति कथम् उपनिषदः एवं कर्तुं शक्नुवन्ति कुतः लोकप्रसिद्धं यत् तत् शास्त्रेण अन्यथयितुं न शक्यते शास्त्रं तु ज्ञापकं प्रमाणं न तु कारकं कारकं करोति ज्ञापकं ज्ञापयति तथा च ज्ञापकम् इदं शास्त्रम् उपनिषद्रूपं शास्त्रं वस्तुस्वरूपं ज्ञापयेत् लोकप्रसिद्ध आत्मस्वरूपं पूर्वमुक्तम् अतः कदाचित् इदमेव स्वरूपम् उपनिषदः ज्ञापयेयुः किन्तु इदं स्वरूपम् अन्यथा कर्तुम् उपनिषदः न शक्नुवन्ति अनुभवविरोधात् कुतः अनुभवः न वर्तते इति पूर्वमुक्तं स च न केवलं कस्यचित् अनुभवः सर्वेषामपि स अनुभवः इदानीं गन्धवती पृथिवी एवं तत्तत् वस्तुनः एकैकः स्वभावः वर्तते इदानीम् उपनिषदः आगत्य अथवा अन्यद्वा श्रुतिवाक्यम् आगत्य इदं सर्वम् अन्यथा कर्तुं शक्नोति अतः तत्र दृष्टान्तं वदति न ह्यागमाः सहस्रमपि घटं पठयितुमीशते इदमपि प्रसिद्धं वचनम् इदानीं
श्रुति ही परम प्रमाणं भवतु नाम यद्वा महात्म्यं भवति श्रुते किंतु वस्तुस्वरूपम अन्वेषयितुं श्रुति ही न शक्नोति न केवलम एका श्रुति ही सहस्रम श्रुतयः आगच्छन्तु नाम ते ताः श्रुतयः घटं घट इति बोधयेयुः ज्ञापयेयुः श्रुतयः अपि ताः घटं पटं कर्तुं न शक्नोति ज्ञापक प्रमाणतया स्थिताः श्रुतयः न वस्तुस्वभावम् अन्यथयन्ति घटं पटयितुं यथा न शक्नुवन्ति तद्वदेव लोकप्रसिद्धम् आत्मस्वरूपमपि अन्यथयितुं न ईशते न उपनिषदः समर्थाः भवन्ति तस्मात् अनुभव विरोधात् उपचरितार्था एव उपनिषद इति युक्तम् इति युक्तम् इत्यन्तशङ्का इत्याशयवान् आशंक्य परिहरति युष्मदस्मत् प्रत्यय गोचरयोरिति तर्हि उपनिषदान्तागति इदानीं सर्वं लोके प्रसिद्धम् उपनिषदः अपि अन्यथा कर्तुं न शक्नुवन्ति चेत् तर्हि उपनिषदां का गति इति चेत् उच्यते उपचरितार्थः अर्थात् उपनिषत्सु यदुच्यते तत् तथैव इति न यथा पूर्वमुक्तम् अग्निर्माणवकः इत्येव यथा वा कर्मकाण्डे बहुविधाः अर्थवादाः भवन्ति सर्वत्र मुख्याः अर्थाः न भवति कदाचित् अर्थः गौणः भवति वाक्यानि बहूनि भवन्ति नाम तेषु तेषां कस्मिंश्चित् मुख्ये अर्थे तात्पर्यं न भवति गौणार्थाः ते भवन्ति तद्वत् उपनिषदः अपि कथञ्चित् गुणयोगेन अर्थात् आत्मा ब्रह्म इत्युच्यते चेत् तथा न अयम् आत्मा तथा वर्तते महात्मा अयमात्मा कुतः अयं तु ब्रह्म इति समन्वयाधिकरणे विस्तरेण इदम् उच्यते अग्रे केवलं स्तुत्यर्थं ताः उपनिषदः प्रवृत्ताः आत्मा ब्रह्म अन्यादृशं जीवस्य स्वरूपम् अन्यादृशं वर्तते तथा कुर्वन्ति इत्यादि न मन्तव्यम् इत्येतत् सर्वमपि मनसि निधाय मूले भाष्यकारः आह युष्मदस्मत् प्रत्ययगोचरयोरिति अस्तु अनन्तरं क्रमेण भाष्यस्थपदानां विवरणं भविष्यति अद्य अत्र पाठं समापयामः प्रश्नास्सन्ति चेत् पृच्छन्तु नमस्ते महोदय वदन्तु नमस्ते ह्यस्तनपाठे कश्चन सन्देहः अस्ति अभवनयः इत्यस्य पदच्छेदः किं कः विवर्ता यस्यैते वियदनिलतेजोभवनयः तत्र खलु आम् आम् तत्र समासः वर्तते वियत् वियच्च अनिलश्च तेजश्च आपश्च अवनिश्च इति इतरेतरद्वन्द्वः इत्युच्यते वियदनिलतेजोभवनयः आकाशः वायुः अग्निः आपः पृथिवी इति पञ्चभूतानि वियत् आकाशः अनिलः वायुः वायुः तेजः अग्निः अग्निः अप् इत्युक्तौ अप्रातिपदिकम् आपः जलम् इत्यर्थः एवम् अवनिः पृथिवी पृथिवी अस्तु धन्यवादः नमस्ते आचार्य वदन्तु सद् असद् सद्वा असद्वा इति वक्तुं न शक्यते तदर्थम् एकः श्लोकः उक्तवन्तः भवान् सः श्लोकः अयं श्लोकः स्यात् प्रायः प्रत्येकं सदसत्त्वाभ्यां विचारपदवीं नयत् गाहते तदनिर्वाच्यम् आहुर्वेदान्तवादिनः
अयमेव प्रत्येकं सदस्यत्वात् सदस्यद्वाप्यां विचार पदवीं न यत् अनन्तरं गाहते तदनिर्वाच्यम् आहुः वेदान्तवादिनः धन्यवादः महोदय वदन्तु पूर्वपक्षी यत् उक्तं अप्रयोजनत्वात् ब्रह्मण जिज्ञासनीयं तस्य निराकरणम् एकवारं यदि संक्षेपेण वदति चेत् सम्यक् उच्यता पूर्वपक्षी यत् उक्तं अप्रयोजनत्वात् ब्रह्मण जिज्ञासनीयं तस्य यत् निराकरणमस्ति प्रयोजनत्वं कथं जिज्ञासायाः तस्य विषये यदि संक्षेपेण वदति चेत् सम्यक् पूर्वपक्षिणा उक्तं पुनः स्पष्टीकर्तव्यम् इति खलु आं यतः सिद्धान्तः एतावता नैव आरब्धः अस्ति पूर्वपक्षे स्थित्वा वदामश्चेत् प्रयोजनम् अस्ति चेत् तत् कर्म कर्तव्यं यद्वा कर्म इदानीं ब्रह्मविचारः कर्तव्यः इत्युक्तौ ब्रह्मजिज्ञासा कर्तव्या इति किञ्चित् प्रयोजनं स्यात् अस्य ब्रह्मविचारस्य प्रयोजनं नास्ति चेत् तर्हि विचारः क्रियतां ज्ञानमपि प्राप्यतां तेन किम् अतः निष्प्रयोजने कर्मणि न कुर्यान् निष्फलं कर्म इत्युक्तरीत्या निष्प्रयोजने कर्मणि कोऽपि न प्रवर्तते ब्रह्मविचारः न कर्तव्यः ब्रह्मज्ञानेन ब्रह्मविचारेण ब्रह्मज्ञानं जायते तेन अज्ञानं निवर्तते तेन संसारो निवर्तते इति वक्तव्यमासीत् किन्तु वक्तुं न शक्यते कुतः विरोधः नास्ति ज्ञान अज्ञानयोः आत्मज्ञान आत्म अज्ञानयोः विरोधो नास्ति कुतः विरोधो नास्ति उभयमपि इदम् अनादि प्रागुक्तरीत्या आत्मज्ञानम् अनादितः सर्वेषां वर्तते आत्मज्ञानम् अनादि अनन्तरं संसारोऽपि अनादिः इदानीम् आत्मज्ञानेन संसारः निवर्तनीयश्चेत् अनयोः संसार आत्मज्ञानयोः विरोधो वक्तव्यः विरोधो नास्ति कुतो नास्ति अनादिसंसारः अनादि आत्मज्ञानं तर्हि उभयोरपि अनादित्वेन सहैव अनुवर्तमानत्वात् विरोधाभावे कथम् आत्मज्ञानं संसारं निवर्तयेत् अतः निवर्तयितुं न शक्नोति आत्मज्ञानं न संसारनिवर्तकं तद्विरोधित्वाभावात् तयोर्विरोधाभावः न तयोः निवर्त्यनिवर्तकभावः इति प्रयोजनस्य अभावः उक्तः आम् अस्तु महोदय तत्र याथात्मज्ञानेन सह अनुवर्तते इति उक्तं याथात्मज्ञानस्य स्वरूपं यदि पुनः उच्यते चेत् सम्यक् भवति पूर्वपक्षरीत्या याथात्म्यज्ञानं नाम देहेन्द्रियादिभ्यः पार्थक्येन आत्मज्ञानम् अर्थात् इदानीं पूर्वपक्षी अपि देहः आत्मा इन्द्रियाणि आत्मा इत्येवं न वदति किन्तु यथा इतरेषु आस्तिकदर्शनेषु इदं प्रसिद्धमेव अस्ति देहेन्द्रियादिभ्यः आत्मा भिन्नः तत्र अग्रे सूत्रभाष्यपठनावसरे इदमायाति यद्यपि बुद्धिपूर्वकारी न आत्मनः परलोकसम्बन्धम् अविदित्वा अधिक्रियते आत्मनः इदं रूपद्वयम् अपि ज्ञातव्यम् प्रथमतः आत्मा देहादिभ्यो भिन्नः इति एकं ज्ञानम् इदं तु ज्ञानम् इतरेषाम् अर्थात् अन्येषां नैयायिकानां मीमांसकानां सर्वेषाम् आस्तिकानां वर्तते
आत्मा देहादिभ्यो भिन्नः अतएव देहनाशेपि आत्मनः नाशो न भवति इति ज्ञात्वा देहोत्तरं देहनाशोत्तरं यत् फलं भविष्यति तत् फलं इच्छं कर्म करोति कुतः नष्टेपि देहे फलं अनुभूयते पश्चात् आत्मन अतः आत्मा देहेन्द्रियात् व्यतिरिक्तः इति तु अन्येपि जानन्त्येव किन्तु वेदान्ते कः विशेषः इति चेत् अशनयाद्यतीतम् अपेत ब्रह्म क्षत्रादिभेदम् असंसारी आत्मतत्त्वम् इति भाष्यकारे आत्मा सह यः देहादि व्यतिरिक्तः सः ब्रह्म इव इति तु लोके शास्त्रान्तरे वा न ज्ञातम् अतः इदं वस्तुतः वेदान्तरीत्या आत्मनः याथात्म्यं पूर्वपक्षरीत्या तु इदं सर्वं नास्ति देहेन्द्रियादि व्यतिरिक्तत्वम् आत्मनो याथात्म्यं तच्च सः जानात्येव देहभेदेपि आत्मानम् अनुवर्तमानं प्रत्यभिजानन् देहे देहात् भेदेन आत्मानं जानाति एवञ्च इदम् आत्मयाथात्म्यज्ञानं तस्य वर्तते कदा वर्तते सर्वदा स्वाभाविकमिति अत एव अनादि तथा च आत्मयाथात्म्यज्ञानम् अनादि संसारः अनादिः द्वयोरपि अनादित्वादेव इदं ज्ञायते कुत्र इदं द्वयमनुवृत्तम् आत्मन्येव आत्मयाथात्म्यज्ञानमपि आत्मनि संसारः अपि आत्मनि तर्हि सः इव अनुवृत्त्या इदं ज्ञायते यत् अनयोर्विरोधो नास्ति अस्तु इदानीं तर्हि समापयामः पुनः अग्रिमकक्षासु यदा जिज्ञासा जायते पृच्छन्तु श्वः परश्वः पाठः न भविष्यति कार्यान्तरे स्थलान्तरे अस्मि पुनः सोमवासरे पाठम् अनुवर्तयामः अनिर्वाच्य विद्याद्वितयसचिवस्य प्रभवतो विवर्ता यस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानमृतम् प्रणमाम्यहम्